ओं गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। हरिः ओं देवो सवितरिति सवितः प्रसूवोजज्ञं प्रसूव यज्ञपतिमिति यज्ञपतिं भगाय दिव्याः गन्धर्वाः केतपूरिति केतपूः केतं नः पुनातु वाचः पतिः वाजं नः स्वदतु स्वाहा ध्रुवसदमिति ध्रुवसदं त्वा नृकदं नृसदमिति नृसदं मनः सदमिति मनः सदं इन्द्राय त्वा जुष्टं गृह्णामि जुष्टतममिति जुष्टतमम् अप्सुखदम् अप्सुसदमित्यप्सु सदम् घृतसदमिति घृतसदम् व्योमसदमिति व्योमसदम् पृथिवीसदमिति पृथिवीसदम् अन्तरिक्षसदमित्यन्तरिक्षसदम् दिविसदमिति दिविसदं देवसदमिति देवसदं नाकसदमिति नाकसदं अपामरसं उद्वयसमित्युतवयसं सूर्येशन्तं समाहितमिति समाहितं अपामरसस्य जहारसः तं वः गृह्णामि उत्तममित्युत्तमम् ग्रहाः ऊर्जाहुतय इत्यूर्जा आहुतयः व्यन्तः विप्राय मतिं मतिखं विष्प्रियाणामिति विष्प्रियाणं वः अहम् इखम् ऊर्जं सम् अग्रभं सम्पृचाविति सम्पृचौस्थः सम्मा भद्रेण प्रिङ्क्तं विपृचाविति विपृचौस्थः वीमापात्मना प्रिङ्क्तम् इन्द्रस्य वज्रः असि वाजसा इति वाजसाः त्वया अयं वाजं सेत वाजस्य नु प्रसव इति प्रसवे मातरं महिम् अदितिं नाम वचसा करामहे यस्याम् इदं विश्वं भुवनम् आविवेशेत्याविवेश तस्यां नः देवः सविता धर्म साविघत अप्स्वित्यपसु अन्तः अमृतम् अप्स्वित्यपसुभेखजम् अपाम उत प्रशस्तिख्वेति प्रशस्तिखो अश्वाः भवत वाजिनः देवेः आपः जहाबः ऊर्मिः प्रतुर्तिरिति प्रतुर्तिः ककुन्मानिति ककुतमन्न वाजसा इति वाजसाः तेन अयं वाजं सेत वातः वामनः वागन्धर्वाः सप्तविघोषतिरिति सप्तविघोषतिः ते अग्रे अश्वम् अयुञ्जन् ते अस्मिन् जवम् आदधुः वातरग्गुहा इति वातरग्गुहाः भववाजिन्न युज्यमानः इन्द्रस्येवेतीन्द्रस्य इव दक्षिणः श्रिया एधि जुञ्जन्तु त्वा मरुतः विश्ववेदस इति विश्ववेदसः आते त्वष्टापत्स्विति पतत्सु जवम् दधातु जवः जहाते वाजिन्न निहित इति निहितः गुहा जः शेने परितः अचरत च वाते तेन नः वाजिन्न बलवानिति बलवान्न बलेन वाजजिदिति वाजजित च भव समनि च पारैष्णुः वाजिनः वाजजित इति वाजजितः वाजम् सरिक्षन्तः बृहस्पतेः भागम् अवजिघ्रत देवस्य अह
सवितुः सवे सत्य सवस इति सत्य सवसाः बृहस्पतेः उत्तममित्युत्तमं नाकं रुहेयम् इन्द्रस्य सत्यप्रसवस इति सत्यप्रसवसः अरुहम् बृहस्पति वाजं जय बृहस्पतये वाचं वदत बृहस्पतिं वाजं जापयत इन्द्र इंद्राय इन्द्रम् एखावः सा सत्या संवागिति संवाक अभूत जया बृहस्पतिं वाजम् अजीजपत अजीजपत बृहस्पतिं वाजं वनस्पतयः विमुच्यध्वम् इन्द्रं वाजजित इति वाजजितः वाजं जेखं वाजिनः वाजजित इति वाजजितः तध्वनः स्कभ्नुवन्तः योजनामिमानाः काष्ठं गच्छत एखः स्याः वाजे क्षिपणिं तुरन्यति ग्रीवायां बद्धः अपि कक्ष इत्यपि कक्षे आसनीक्रतुं दधिक्रा इति दधिक्राः अनु सग्गु सनिख्यदत सग्गु सनिष्यददिति सनिष्यदत कथम् अंकाग्गुसे अनु आपनी फनदित्यापनी फनत स्वाहा उत स्म अस्य द्रवतः तुरन्यतः पर्णं न वेहे अनुवाति प्रगर्धिन इति प्रगर्धिनः शेनस्येवेति शेनस्य इव ध्रजतः अंकसं परिदधिक्रावण इति दधिक्रावणः सह ऊर्जातरित्रकः स्वाहा शम्मनः भवन्तु वाजिनः हवेखु देवतातेति देवतातामितद्रव इति मितद्रवः स्वर्का इति सुअर्काः जम्भयन्तः अहिं वृकं रक्षागुषे सनेमि अस्मत् जुयवन्न अमीवाः तेनः अर्पन्तः हवनश्रुत इति हवनश्रुतः भवं विश्वे शृण्वन्तु वाजिनः मितद्रव इति मितद्रवः सहस्रसा इति सहस्रसाः मेधसातेति मेधसाता सनिक्षवः महाहाजे धनं समिथिक्विति इथेखु जभ्रिरे वाजे वाज इति वाजे पाजे अगत वाजिनः नः धनीखु विप्राः अमृताः ऋतज्ञा इजृतज्ञाः अस्य मध्वः पिबत मादयध्वम् तृप्ताः जात पथिभिरिति पथिभिः देवजानैरिति देवजानैः आमावाजस्य प्रसव इति प्रसवः जगम्यात आ इमे इति मे द्यावा पृथिवी इति द्यावा पृथिवी विश्वरूपे इति विश्वरूपे आमागन्तं पितरा मातरा च आमासो महा अमृतत्वेनेत्यमृतत्वेन गम्यात सश्रीवाग्गुस इति सश्रीवाग्गुसः निमृजाना इति निमृजानाः आपये स्वाहा स्वापय इति सु आपये अपि जायेत्यपि जाय क्रतवे वसवे अहर्पतये अहः पतय इत्याहः पतये अह्ने मुग्धाय मुग्धाय वैनघोषिणाय विनघोषिण इति विनघोषिणे अन्त्यायनायेत्यन्त्य आयनाय अन्त्याय भुवनाय भुवनाय भुवनस्य पतये अधिपतय इत्यधिपतये आयुः यज्ञेन कल्पतां प्राणः चक्षुः श्रोत्रं पृष्ठं यज्ञः यज्ञेन कल्पतां प्रजापतिरिति प्रजापतेः प्रजा इति प्रजाः अभूम स्वाहा देवाः अगन्म अमृताः अभूम
अस्मि इत्यस्मै वः अस्तु इन्द्रियम् अस्मि इत्यस्मै नृम्नम् उत क्रतुः अस्मि इत्यस्मै प्रत्याग्गुषे सन्तु वः नमः मात्रे पृथिव्यै नमः मात्रे पृथिव्यै इयं ते राटजन्ता असि जमनः ध्रुवः धरुणः कृच्छ्रित्वा क्षेमाय रज्जैपूखाय वाजस्य इमं प्रसव इति प्रसवः सुखुवे सुसुव इति सुसुवे अग्रे सोमं राजानम् ओखधिखो अप्स्वित्यपसुताः अस्मभ्यं मधुमतीरिति मधुमतीः भवन्तु भजं राष्ट्रे जागृयाम पुरोहिता इति पुरोहिताः स्वाहा वाजस्य इमं प्रसव इति प्रसवः शिश्रिरे दिवम् इमा च विश्वा भुवनानि सम्राडिति सम्राट हरित्सन्तं दापयति प्रजानन्निति प्रजानन् सहानहारयिं सर्ववीरमिति सर्ववीरं निगच्छतु स्वाहा वाजस्य नु प्रसव इति प्रसवः आबभूव इमा च विश्वा भुवनानि सर्वतः स नेमि राजा परिजाति विद्वान् प्रजामिति प्रजां पुष्टिं वर्धयमानः अस्मि इत्यस्मै स्वाहा सोमं राजानम् अवसे अग्निम् अन्वारभामः इत्यनु आरभामहे आदित्यान्न विष्णुं सूर्यं ब्रह्माणं च बृहस्पतिं स्वाहा अर्जमनं बृहस्पतिं इन्द्रं दानाय चोदय वाचं विष्णुं सरस्वतीं सवितारं च वाजिनं स्वाहा अग्ने अच्छवद इह नः प्रतीनः सुमना इति सुमनाः भव प्रणः गच्छ सहस्रजिदिति सहस्रजित त्वं हि धनदा इति धनदाः असि स्वाहा प्रणः गच्छतु अर्जमा पूखा बृहस्पतिः वाकदेवी ददातु नः स्वाहा सरस्वती वाचः जन्तुः जन्त्रिये दधामि बृहस्पतिः त्वा साम्राज्येनेति साम्राज्येन अभिषिञ्चामि असौ अग्निः एकाक्षरेणेत्येक अक्षरेण प्राणम् उत अजयत तम् उत जेखम् अश्विनौ द्व्यक्षरेणेति द्वि अक्षरेण द्विपद इति द्विपदः मनुख्यान्न उत अजयताम् तान्न विष्णुः त्र्यक्षरेणेति त्रि अक्षरेण त्रीन्न लोकान्न सोमः चतुरक्षरेणेति चतुः अक्षरेण चतुःपदः चतुःपद इति चतुःपदः पशून्न पूखा पञ्चाक्षरेणेति पञ्च अक्षरेण पञ्चदिशः ताः सविता खडक्षरेणेति खट अक्षरेण खट ऋतून्न मरुतः सप्ताक्षरेणेति सप्त अक्षरेण सप्तग्राम्यान्न अजयन्न बृहस्पतिः अष्टाक्षरेणेत्यष्ट अक्षरेण गायत्रीं ताम् मित्रः नवाक्षरेणेति नव अक्षरेण त्रिवृतमिति त्रिवृतं स्तोमं वरुणः दशाक्षरेणेति दश अक्षरेण विराजमिति विराजम् इन्द्रः एकादशाक्षरेणेत्येकादश अक्षरेण त्रिस्तुभं त्रिस्तुभमिति त्रिस्तुभं विश्वे देवाः द्वादशाक्षरेणेति द्वादश अक्षरेण जगतिं
वसवः त्रयोदशाक्षरेणेति त्रयोदश अक्षरेण त्रयोदशमिति त्रयः दशम रुद्राः चतुर्दशाक्षरेणेति चतुर्दश अक्षरेण चतुर्दशमिति चतुर्दशम् आदित्याः पञ्चदशाक्षरेणेति पञ्चदश अक्षरेण पञ्चदशमिति पञ्चदशम् अदितिः षोडशाक्षरेणेति षोडश अक्षरेण षोडशम् प्रजापतिरिति प्रजापतिः सप्तदशाक्षरेणेति सप्तदश अक्षरेण सप्तदशमिति सप्तदशम् एकः ते निर्ऋत इति निहीरिते भागः तं जुषस्व स्वाहा अग्निनेत्रेभ्य इत्यग्निनेत्रेभ्यः देवेभ्यः पुरः सद्भ्य इति पुरः सतभ्यः स्वाहा यमनेत्रेभ्य इति यमनेत्रेभ्यः दक्षिणासद्भ्य इति दक्षिणासतभ्यः विश्वदेवनेत्रेभ्य इति विश्वदेवनेत्रेभ्यः पश्चात्सद्भ्य इति पश्चात्सतभ्यः मित्रावरुणनेत्रेभ्य इति मित्रावरुणनेत्रेभ्यः वामरुन्नेत्रेभ्य इति मरुतनेत्रेभ्यः वा उत्तरासद्भ्य इत्युत्तरासतभ्यः सोमनेत्रेभ्य इति सोमनेत्रेभ्यः उपरिसद्भ्य इत्युपरिसतभ्यः दुवस्वद्भ्य इति दुवस्वतभ्यः ये देवाः अग्निनेत्रा इत्यग्निनेत्राः पुरः सद इति पुरः सदः तेभ्यः यमनेत्रा इति यमनेत्राः दक्षिणासद इति दक्षिणासदः विश्वदेवनेत्रा इति विश्वदेवनेत्राः पश्चात्सद इति पश्चात्सदः मित्रावरुणनेत्रा इति मित्रावरुणनेत्राः मरुन्नेत्रा इति मरुतनेत्राः उत्तरासद इत्युत्तरासदः सोमनेत्रा इति सोमनेत्राः उपरिसद इत्युपरिसदः दुवस्वन्तः अग्नेशस्वपृतनाः अभिमातीरित्यभिमातीः अपस्य दुष्टरः दुस्तर इति दुस्तरः तरन्न अरातीः वृचः धाः यज्ञवाहसीति यज्ञवाहसे उपाघोषो इत्युपघोषोः वीर्येण जुहोमि हतं रक्षः स्वाहा रक्षसं त्वाभ्यधाय अवदिग्म रक्षः अवदिग्म अमुम् असौ हतः सविता त्वा सवानम् सुवतम् अग्निः गृहपतीनामिति गृहपतीनाम् सोमः वनस्पतीनां बृहस्पतिः वाचे इन्द्रः ज्येष्ठ्याय रुद्रः पशुभ्य इति पशुभ्यः मित्रः सत्यः वरुणः धर्मपतीनामिति धर्मपतीनाम् इमं देवाः असवत्नं सुवध्वं महति क्षत्राय ज्येष्ठ्याय जानराज्यायेति जानराज्याय इन्द्रस्य इन्द्रियाय इमम् अमुख्यपुत्रम् अमुख्ये पुत्रम् अस्य विषे एकः वः अमी इत्यमी राजा सोमः अस्माकं ब्राह्मणानां राजा हरिः ओम् अपः देवाः मधुमतीरिति मधुमतीः अगृह्णन् ऊर्जस्वतीः राजस्व इति राजस्वः चितानाः जाभिः मित्रावरुणौ अभि असिञ्चन् जाभिः इन्द्रम् अनयन् अति अरातिः वृष्णः ऊर्मिः असि राष्ट्रदा इति राष्ट्रदाः राष्ट्रम् मे देहि स्वाहा अमुक्मै वृखसेन इति वृखसेनः अर्थेत इत्यर्थ इतः स्थ दत्त ओजस्वतीः आपः परिवाहिनीः परिवाहिनीरिति परिवाहिनीः अपाम् पतिः अपाम् गर्भः
सूर्यत्वचस इति सूर्यत्वचसः सूर्यवर्चस इति सूर्यवर्चसः मन्दाः व्रजक्षित इति व्रजक्षितः वासाः शविष्ठाः शक्वरीः जनभृत इति जनभृतः विश्वभृत इति विश्वभृतः आपः स्वराज इति स्वराजः मही क्षत्रं क्षत्रियाय वन्वानाः अनावृताः सीदत सहोजस इति सह ओजसः दधतीः सोमस्य त्विखिः असि तवेवेति तव इव मे त्विखिः भूयात् अग्नये स्वाहा सोमाय सवित्रे सरस्वत्यै पूष्णे बृहस्पतये इन्द्राय भूखाय श्लोकाय अघोषाय भगाय अर्जम्ने अनिवृष्टमित्यनिवृष्टम् असि वाचः बन्धुः तपोजा इति तपः जाः सोमस्य दात्रम् असि स्वाहा राजस्व इति राजस्वः सधमाद इति सधमादः द्युम्निः आपः एताः अनावृष्टाः अपस्याः वसानाः पस्यासु चक्रे वरुणः सधस्थमिति सधस्थम् अपम् शिशुः मातृतमास्विति मातृतमासु अन्तरित्यन्तः क्षत्रस्य उर्वम् असि जरायुजोनिः नाभिः इन्द्रस्य वात्रघ्नमिति वात्रघ्नम् मित्रस्य वरुणस्य त्वया रजम् वृत्रम् वधेत द्रिवारुजाक्षुमापात एनम् प्राञ्चम् प्रत्यञ्चम् तिर्यञ्चम् दिग्भ्य इति दिक्भ्यः पात आविः मर्जाः आवित्त इत्यावित्तः अग्निः गृहपतिरिति गृहपतिः आवित्त इत्यावित्तः इन्द्रः वृद्धश्रवा इति वृद्धश्रवाः आवित्तावित्यावित्तो मित्रावरुणो धृतव्रताविति धृतव्रतौ आवित्त इत्यावित्तः पूखा विश्ववेदा इति विश्ववेदाः आवित्ते इत्यावित्ते द्यावा पृथिवी इति द्यावा पृथिवी विश्वशम्भुवाविति विश्वशम्भुवौ आवित्तेत्यावित्ता अदितिः उरुशर्मेत्युरुशर्मा अविष्टा इत्यवइष्टाः दन्दशूकाः प्राचीम् आरोह गायत्री त्वा अवतु रथन्तरमिति रथम् तरम् साम त्रिवेदिति त्रिभृतस्तु महावसन्तः ऋतुः ब्रह्म द्रविणम् दक्षिणम् आरोह त्रिष्टुप त्रिस्तुभिति त्रिस्तुप त्वा अवतु बृहत साम पञ्चदश इति पञ्चदशः स्तोमः ग्रीक्मः ऋतुः क्षत्रम् द्रविणम् प्रतीचीम् आरोह जगति त्वा अवतु वैरूपम् साम सप्तदश इति सप्तदशः स्तोमः वरेखाः ऋतुः वृट द्रविणम् उदीचीम् आरोह अनुष्टुप अनुस्तुवित्यनुस्तुप त्वा अवतु वैराजम् साम एकविघोष इत्येकविघोषः स्तोमः शरत ऋतुः फलम् द्रविणम् ऊर्ध्वम् आरोह पङ्क्तिः त्वा अवतु शाक्वररेवते इति शाक्वररेवते सामनी इति सामनी त्रिणवत्रयस्त्रिघोषौ त्रिणवत्रयस्त्रिघोषाविधि त्रिणवत्रयस्त्रिघोषौ स्तोमौ हेमन्तशिशिरौ हेमन्तशिशिरौ ऋतु इषृतु वृचः द्रविणम् प्रत्यस्तमिति प्रति अस्तम् नमुचेः शिरः मृत्युः पाहि ओजः अशीसः अमृतम् हिरण्यरूपाविति हिरण्यरूपौ उखसः विलोक इति विलोके उभौ इन्द्रौ उत इथः सूर्यः च आरोहतम् वरुण मित्रगर्तम् ततः
रक्षाथम् अदितिम् अदितिम् च मित्रः असि वरुणः असि सोमस्य त्वाद्युम्नेन अभिषिञ्चामि अग्नेः भ्राजसा सूर्यस्य वर्चसा इन्द्रस्य इन्द्रियेण क्षत्राणां क्षत्रपतिरिति क्षत्रपतिः तेधि अतिदिद्युन्न पाहि प्रपर्वतस्य वृषभस्य पृष्ठात् नावाः चरन्ति स्वसिच इति स्वसिचः इयानाः ताः अववृत्रन् अधराक उदक्ता इत्युत अक्ताः अहिम् बुद्ध्यम् अनुरीयमानाः विष्णोः विक्रमणमिति विक्रमणम् असि विक्रान्तमिति विक्रान्तम् क्रान्तम् प्रजापति इति प्रजापति न त्वतोहेतानि अन्यः प्रजापत इति प्रजापते न त्वत एतानि अन्यः विश्वारूपाणि परिता बभूव कामा इति यत कामाः ते जुहुमः तत नः अस्तु अयम् अमुख्य पिता असौ अस्य पिता वयम् स्याम पतयः रयीणां स्वाहा रुद्रजत ते कृवि परम् नाम तस्मिन् भूतम् असि अमेष्टमित्यमा इष्टम् असि स्वाहा मित्रावरुणयोः त्वा प्रशास्त्रोरिति प्रशास्त्रो प्रशिखेति प्रशिखार्जुनग्मे अव्यधायित्वा स्वधायित्वा अरिष्टः अर्जुनः मरुतं प्रसवेनेति प्रसवेन जय आपाम मनसा सम्म इन्द्रियेण माते इन्द्र ते वयं तुराखाट अयुक्ता सह अब्रह्मता विदशाम तिष्ठ रथम् अधीजम् वज्रहस्तेति वज्रहस्त आर्ष्मिन् देवजमसि श्वश्वानितिषु अश्वान्न अग्नये गृहपतय इति गृहपतये स्वाहा सोमाय वनस्पतये मरुताम् ओजसे इन्द्रस्य इन्द्रियाय पृथिवी मातः माहिगोषीः मो इति मो अहम् त्वम् खग्गोषः शुचिखत शुचिसदिति शुचिसत वसुः अन्तरिक्षसदित्यन्तरिक्ष सत होता वेदिखत वेदि सदिति वेदि सत अतिथिः दुरोण सदिति दुरोण सत नृखत नृसदिति नृ सत वर सदिति वर सत ऋत सदिश्रित सत व्योम सदिति व्योम सत अब्जा इत्यपजाः गोजा इति गोजाः ऋतजा इजृतजाः अद्रिजा इत्यद्रिजाः ऋतं बृहत् इयत असि आयुः मरीधेः जुङ्गवृचः ऊर्क ऊर्जम् इन्द्रस्य वाम वीर्यकृत इति वीर्यकृतः बाहु इति बाहु अभ्युपावहरामीत्यभि उपावहरामि शोना असि सुखदा सुसदेति सुसदा क्षत्रस्य योनिः स्योनम् आसीद सुखदम् सुसदामिति सुसदम् क्षत्रस्य योनिम् निससाद धृतव्रत इति धृतव्रतः वरुणः पश्चासु आसाम्राज्यायेति साम्राज्याय सुक्रतुरिति सुक्रतुः अभिभूरित्यभिभूः असि एताः ते पञ्च दिशः कल्पन्तं ब्रह्मन् त्वं ब्रह्मा असि सविता सत्यप्रसव इति सत्यप्रसवः वरुणः सत्योजा इति सत्योजाः इन्द्रः विशौजाः रुद्रः सुषेव इति सुषेवः बहुकारेति बहुकार श्रेयस्कर श्रेयः करेति श्रेयः कर भूयस्कर भूयः करेति भूयः कर तेन मेरुध्य अग्निः पृथुः धर्मणः पतिः जुखानः
अग्निः पितुः धर्मणः पतिः आज्यस्य भेतु स्वाहा स्वाहा कृता इति स्वाहा कृताः सूर्यस्य रश्मिभिरिति रश्मिभिः जतध्वं सजातानामिति सजातानां मध्यमेष्ठ्याय मध्यमेष्ठ्यायेति मध्यमेष्ठ्याय सवित्रा प्रसवित्रेति प्रसवित्रा सरस्वत्या वाचा त्वष्ट्रारूपैः पूष्णा पशुभिरिति पशुभिः इन्द्रेण अस्मे इत्यस्मे बृहस्पतिना ब्रह्मणा वरुणेन ओजसा अग्निना तेजसा सोमेन राज्ञा विष्णुना दशम्या देवतया प्रसूत इति प्रसूतः प्रसर्पामि अश्विभ्यामित्यश्विभ्यां पच्यस्व सरस्वत्यै इन्द्राय सूत्राम्न इति सूत्राम्ने वायुः पूतः पवित्रेण प्रत्यङ्ग सोमः अतिश्रुत इत्यतिश्रुतः इन्द्रस्य दुर्जः सखा हुवित अङ्गजवमन्त इति यवमन्तः जवमचित यथा दान्ते अनुपूर्वमित्यनुपूर्वम् वियोयेति विजूय इहेहेतिह इह तेखम् कृणुहि भोजनानि जे बर्हिखः नम उक्तिमिति नमः उक्तिं जजन्ति अश्विभ्यामित्यश्विभ्यां त्वा सरस्वती इन्द्राय सूत्राम्न इति सूत्राम्ने जुवम् सुरामम् अश्विना नमुचौ आसुरे स चाभिपिपानेति विपिपाना शुभः पति इति पति इन्द्रम् कर्मस्विति कर्म सु आवतम् पुत्रमिवेति पुत्रम् इव पितरौ अश्विना उभा इन्द्र आवथुः काव्यैः दग्गोसनाभिः जतसुरामम् वि अपि वः शचीभिः सरस्वती त्वामघवन्निति मघवन् अभिष्णक हरिः ॐ जुञ्जानः प्रथमम्